श्रीगुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षं देवं विश्वाख्यं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभं विश्वतः परमं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदः पुरुषस्तः विश्वमुपजीवति पदं विश्वस्यात्मे स्वदगुं शिवमच्युतं नारायणं महाद्येवं विश्वामारं परायणं नारायणगणं ब्रह्मतत्त्वं नारायणपरः नारायणकरो ज्योतिर्नारायणपरः यक्षगिञ्जिच्चदत्यस्तं विश्वते शूरते विवा अन्तर्कयित्यतः सर्वं यात्वनारायणस्थितः अनन्तमव्ययं कैवकुन्तमग्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकम् इदयं दापदोमुखम् अधो नित्यापि तस्यां तु नात्यावकरितिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महत् सन्ततं शिलारिस्तुलं पत्याघोषसन्निभं तस्यान्ते सुखिरगुं सूक्ष्मं तस्मिन् सर्वप्रतिष्ठितं तस्य मत्ते महातत्तर्विश्वाच्च विश्व